ॐ श्री गुरुमेधा दक्षिणामूर्तये नमः। अद्वन्द्वनेत्रममलेन्दुकलावतंसं हंसावलम्बितसमानजटाकलापम् आनीलकण्ठमुपकण्ठमुनिप्रवीरान् अध्यापयन्तमवलोकय लोकनाथम्। अथ कवचम्। शिरो मे दक्षिणामूर्तिरव्यात्फालं महेश्वरः दिशौ पातु महादेवः श्रवणे चन्द्रशेखरः कपोलौ पातु मे रुद्रो नासां पातु जगद्गुरुः मुखं गौरीपतिः पातु रसनां वेदरूपधृत् दशनां त्रिपुरध्वंसी चोष्ठं पन्नगभूषणः अधरं पातु विश्वात्मा हनू पातु जगन्मयः चुबुकं देवदेवस्तु पातु कण्ठं जटाधरः स्कन्धौ मे पातु शुद्धात्मा करौ पातु यमान्तकः कुचाग्रं करमध्यं च नखरां शङ्करः स्वयम् हृन्मे पशुपतिः पातु पार्श्वे परमपूरुषः मध्यमं पातु शर्वो मे नाभिं नारायणप्रियः कटिं पातु जगद्भर्ता सक्थिनी च मृडस्वयं मरारिः पातु मे पादौ पातु सर्वाङ्गमीश्वरः। इतीदं कवचं देवी परमानन्ददायकम् ज्ञानवागर्थदं वीर्यमणिमादिविभूतिदम् आयुरारोग्यमैश्वर्यमपमृत्युभयापहम्। प्रातःकाले शुचिर्भूत्वा त्रिवारं सर्वदा जपेत्। नित्यं पूजा समायुक्तः संवत्सरमतन्द्रितः जपेत्त्रिसन्ध्यं यो विद्वान् वेदशास्त्रार्थपारगः गद्यपद्यैस्तथा चापि नाटकाः स्वयमेव हि निर्गच्छन्ति मुखाम्बोजात् सत्यमेतन्न संशयः।